स्वयंभुवो मनुरथो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्ना स्रष्टारमापशरणं भवदंग्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजाः सृजति मय्यव निर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगं व्यचिन्तीत् आहा विभो जलमहं न्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्ग्रियुगलं शरणं गतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्टमात्र वपुरुत्पतितः पुरस्तात् भूयोत्तकुम्भिसदृशः समजृम्बतास्त्वम् अभ्रे तथा विदमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विदिरगात् सह सूनुभिः स्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेद् अजितस्य माया इत्थं विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोरघोरम् तं ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्र हर्षुलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिः अवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालदिः अवाङ्मुखघोरघोणः तूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णः स्तोत्रोन्मुनीन् शिशिरयन् अवतेरिथत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीम् अघवेशयस्त्वम् दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशिताम् झटिति कूटकिटिर्विभो त्वम् आपातु कानविगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधा अदधाः सलीलम् अभ्युद्धरन्नतधराम्
दशनाग्रलग्नम् मुस्ताङ्कुराङ्कित इव अधिकपीवरात्मा उद्धूतघोरसलिला जलदेरुदञ्चन् क्रीडावराह वपुः ईश्वर पाहि रोगात् नारायण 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 नारायण